इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः नवनीत मिश्रः। अग्रे मुख्य वार्ताः। केन्द्र प्रशासनेन मॉडर्ना इति कोविड सूच्यौषधस्य सीमितस्य उपयोगस्य कृते अनुमतिः दत्ता। विदेश मंत्री डॉ एस जयशंकरः उक्तवान् यत् महामारीं विरुध्य अन्ताराष्ट्रिय सहकार्यम् आवश्यकम् अस्ति। वित्तमंत्री सीतारामन् इत्यनया उक्तं यत् नरेन्द्र मोदिनः प्रशासनम् अर्थव्यवस्थां विनियन्तुं प्रणालीबद्ध रीत्या च परिष्कारं कर्तुं दृढ़संकल्पितम् अस्ति। अपि च संसदः मानसून सत्रस्य आयोजनं जुलाई मासस्य ऊनविंशति दिनांकतः अगस्त मासस्य त्रयोदश दिनांक पर्यन्तं भविष्यति। प्रियाः श्रोतारः, अखिले हि देशे अष्टादश वर्षात् अधिक वयोवर्गीय जनेभ्यः शासकीय केन्द्रेषु निःशुल्कं सूच्यौषध प्रदानाभियानं प्रचाल्यते। एतदर्थं निवेद्यते यत् सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु। सममेव उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखनासिकावरकं धारयन्तु, सामाजिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विशदीकृत्य। नीति आयोग इत्यस्य सदस्येन डॉ वी के पॉल इत्यनेन गतदिने संसूचितं यत् अन्ताराष्ट्रिय स्तरे विकसितस्य मॉडर्ना इति कोविड सूच्यौषधस्य सीमितस्य उपयोगस्य कृते अनुमतिः दत्ता। वार्ताहरैः सह वार्तायां डॉ पॉल इत्यनेन उक्तं यत् मॉडर्ना इति सूच्यौषधस्य भारतस्थ सहसंस्थया सिप्ला इति माध्यमेन प्राप्त आवेदनस्य स्वीकृतिः दत्ता अस्ति। सः उक्तवान् यत् अनेन सद्यः एव भविष्यत्काले भारते सूच्यौषधस्य प्राप्तेः सम्भावना अस्ति। सममेव अनेन देशे सूच्यौषधस्य उपलब्धतायां वृद्धिः भविष्यति। डॉ पॉल इदम् अपि उक्तवान् यत् अन्ताराष्ट्रिय स्तरे विकसितस्य अन्येषाम् अपि सूच्यौषधानां विशेषरूपेण फाइजर, जॉनसन एंड जॉनसन इत्युभयोः सूच्यौषधयोः उपलब्धतां सुनिश्चितीकर्तुम् अपि प्रयासाः क्रियन्ते। ये प्रक्रियायां सन्ति। विदेश मंत्री डॉ एस जयशंकरः उक्तवान् यत् महामार्याः काले सूच्यौषधानां, औषधानां, पीपीई किट, ऑक्सीजन इत्येषाम् उपलब्धतां अन्ताराष्ट्रिय सहायतया एव सुनिश्चितीकर्तुं शक्यते। इटली देशस्य मोटेरा स्थले गतदिने G20 इति समूहस्य विदेश मन्त्रीणाम् उपवेशनं सम्बोधयन् डॉ जयशंकरः उक्तवान् यत् संस्थागत स्तरे बहुपक्षवादस्य आवश्यकता अनुभूयते। सः उक्तवान् यत् परिष्काराः बहुविधाः भवितुं शक्नुवन्ति, परन्तु सूच्यौषधानां तात्कालिक रूपेण व्यवस्था प्राथमिकतायां भवितव्या। तेन उक्तं यत् इदानीं अर्थव्यवस्थायाः क्षेत्रे, विनिर्माणस्य, खाद्य स्वास्थ्य सेवायाश्च क्षेत्रे वैश्विक विकेन्द्रीकरणस्य आवश्यकता अस्ति। तेन समानान्तरेण आपूर्ति श्रृंखलायाः विकासे विशेष बलं प्रदत्तम्। संसदीय विषयानां मन्त्रिमण्डलीय समित्या जुलाई मासस्य ऊनविंशति दिनांकतः अगस्त मासस्य त्रयोदश दिनांक पर्यन्तं संसदः मानसून सत्रस्य आयोजनस्य कृते अनुशंसा कृता। अस्मद् वार्ताहरैः संसूचितं यत् समित्या अन्तिमरूपेण तिथिं निश्चितीकर्तुं गते सप्ताहे एव एकम् उपवेशनं कृतम् आसीत्। अस्मिन् सत्रे सदने नैकानि विधेयकानि प्रस्तूयन्ते। सत्रे विंशतिः कार्यदिवसाः भविष्यन्ति। वित्तमन्त्री निर्मला सीतारामन् इत्यनया उक्तं यत् नरेन्द्र मोदिनः प्रशासनम् अर्थव्यवस्थां विनियन्तुं प्रणालीबद्धरीत्या च परिष्कारं कर्तुं दृढ़संकल्पितम् अस्ति। सा उक्तवती यत् अर्थव्यवस्थायाः शनैः शनैः परिवर्तनकरणस्य अपेक्षया पूर्णरूपेण परिवर्तनस्य आवश्यकता अस्ति। आंग्लभाषायाः एकस्मिन् दैनिक समाचारपत्रे प्रकाशिते लेखे श्रीमत्या लिखितं यत् एकनवत्यधिक ऊनविंशतितमे ख्रिस्ताब्दे आरब्धेन उदारीकरणस्य नीत्या सहैव अर्थव्यवस्थायां नूतनाः कार्यक्रमाः आनीताः। वित्तमन्त्री लिखितवती यत् प्रधानमन्त्रिणा नरेन्द्रमोदिना शासनस्य प्रथमे कार्यकाले 12% पुरातनाः विधयः, तत्रैव द्वितीये कार्यकाले 58% मितादपि अधिकाः विधयः निरस्तीकृताः सन्ति। इति वार्ताः।